श्री स्वामी समर्थ देवराजसेव्यमानपावनादिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दतं दिगम्बरं काशिकापुरादिनाथकालभैरवं भजे देवराजसेव्यमानपावनादिपङ्कजं व्यालयज्ञसूत्रबिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुरादिनाथकालभैरवं भजे नुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमङ्गुजाक्षमक्ष शूलमाक्षरं काल भजे भानुकोटिभास्वरं भवाप्तिदारपरकरं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुरादिनाथकालभैरवं भजे शूलकण्ठपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं भी प्रभुविचित्रताण्डवं भी प्रियं काशिकापुरादिनाथकालभैरवं भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुविचित्रताण्डवं प्रियं काशिकापुरादिनाथकालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं चितं समस्तलोकविग्रहं विनिकर्णन्मनोज हेम किञ्चिदिरं काशिकापुरादिनाथ भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं चितं समस्तलोकविग्रहं विन्निकर्णमनोजयज्ञ हेम किन्निकल्शिरं काशिकापुरादिनाथकालभैरवंशजये धर्मसेतुपालकं तधर्वमार्गनाशनं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुरादिनाथकालभैरवं भजे हे धर्म धर्मसेतुपालकं तधर्वमार्गनाशनं कर्मपाशमोचकं सुशर्मदायकं निवम् स्वर्णवर्णशेषपाशोभिताङ्गमण्डलं काशिकापुरादिनात् कालभैरवं भजे रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमन्द्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करलालद्रष्टमोक्षनं काशिकापुरादिनात् कालभैरवं भजे रत्नपादुकाप्रभाभि रामपादयुग्मकं नित्यं द्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालद्रष्टमोक्षनं काशिका कालभैरवं भजे अट्टहासभिन्नपद्मजाण्डकोशसन्तति दृष्टिपातनष्टनादजालकं उग्रशासनम् अष्टसिद्धिदायकं कपालमालिकादरं का काशिकापुराधिनाथकालभैरवं भजे अष्टहासभिन्नपद्मजाण्डकोषसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकादरम् काशी का काल भजे भूत संग नायकं विशाल काशीवास लोक पुण्य पाप काशीवासलोकपुण्यपशोधक विभु नीति मार्ग मगकोविद पुरातन जगतपति काशिकापुरादिनाथ कालभैरव भजे भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं का विभु कीर्नीतिमार्गकोविदं काशी का पुरातनं जगत्पतिं काशिका कालभैरवं भजे कालभैरवं भजे श्रीस्वामी समर्थ घरात रोज सकाळी संध्याकाळी श्री कालभैरवाष्टक स्तोत्र लावल्यामुळे घरातील नकारात्मक ऊर्जा चुटकीसरशी दूर होईल आणि घरामध्ये सकारात्मक ऊर्जेचा प्रवाह वाढेल आणि श्री स्वामी समर्थांची कृपा आपल्या घरावरती अखंड राहील तर श्री कालभैरवाष्टकाचे स्तोत्राचे पठण तुम्ही सकाळ संध्याकाळी करा किंवा मोबाईलवरती घरामध्ये लावून ठेवा त्याचा अतिशय सकारात्मक प्रभाव तुमच्या घरावरती दिसून येईल श्री स्वामी समर्थ